శ్రీ కుమార మంగళ స్తోత్రం పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం పల్లి इग्नू पविती कृत भोगी राजो गणாதி गजराज वक्त्र सुराति राज अर्चित पादपदन सदा कुमारय शुभम करोतु सदा कुमारय शुभम करोतु पिधातृपद्माक्षमहोक्षवाः सरस्वती श्रीगिरिजा समेता आयुः श्रियम् भूमिम् अनन्तरूपं भद्रं कुमाराय शुभं दिशन्तु मासाश्च पक्षाश्च दिनानि ताराः राशिश्च योगाः कर्णानि सम्यक् ग्रहाश्च सर्वे अदितिजा समस्ताः श्रियं कुमाराय सुभं दिसन्तु श्रियं कुमाराय दिशन् दिसं शुभं दिसन्तु ऋतुवसुरा चायुस्था दक्षिणनाम धेय पुष्पा शस्वसुरभिका कुमार कौत श्रिय कुमार शुभ कौ भानुस्त्रिलोके तिलको अमलात्मा कस्तूरिकालं कृतवामभागः पम्पासरश्चैव ससागरश्च श्रियं कुमाराय शुभं करोतु श्रियं कुमाराय शुभं करोतु भास्वत्सुता रोचिकिरीटभूषा कीर्त्या समं शुभ्रसुगात्रसोपा सरस्वती सर्वजनाभिवन्द्या श्रियं कुमाराय शुभं करोतु श्रियं कुमाराय सुभं करोतु आनन्दयन् इन्दुकलावतं सो मुखोत्पलं पर्वतराजपुत्या स्पृशन् सलीलं कुचकुंभयुग्मं श्रियं कुमाराय सुभं करोतु श्रियं कुमारा सुभम करो तू वृश्चित तहा पिनाकी गिरिंद्र जालं कृतवाम भागा समस्त कल्याण करा श्रीतानं श्रीयकुमाराय शुभं करो तू श्रीयकुमाराय सुभम लोकान अशेषान अवगाहमाना राज्य पयोपि परिवर्धमाना भागीरथी भासुर वीचिमाला श्रिय कुमाराय शुभम करो तो श्रिय कुमाराय शुभम करो ഹൃദ्यांञ्च మేధాఁచ യശസ്സ విద్యാം ප්‍රඥാംఁచ బుద్ధిఁ బలසම්පතෝఁచ ආอิෂ්‍යံ ആരෝග්‍යం అతివతేజః సదా කුමාරాయ සුභಂ కరోతు సదా කුමාරాయ සුභಂ కరో sul um, pun